लक्षणानि शास्त्रे अभिहितानि मातृतः पितृतः शुद्धः शुद्धभावो जितेन्द्रियः सर्वागमानां सारज्ञः सर्वशास्त्रार्थतत्त्ववित् परोपकारनिरतः जपपूजादितत्परः अमोघवचनशान्तः वेदवेदाङ्गपारगः योगमार्गानुसन्धायी देवता हृदयंगमः इत्यादि गुण संपन्नः गुरुरागम सम्मतः इति। अस्मिन् कलियुगे एतादृश लक्षण लक्षितः सद्गुरुः कुत्र अस्माभिः अवाप्तुं शक्यते इति प्रश्ने निश्चप्रचम् अस्माभिः वक्तुं शक्यते दक्षिणाम्नाय शृंगेरी शारदापीठे षट्त्रिंशत्तमाः जगद्गुरवः श्री श्री भारतीतीर्थ महास्वामिनः उक्त लक्षण विशिष्टाः अस्माभिः द्रष्टुं शक्यन्ते इति। वदन विधुत सूर्यं शुद्ध चित्तैकधार्यं श्रितनगजनि भार्यं विस्मयापादिकार्यं निखिल विदित वीर्यं धर्म संत्राण धुर्यं त्रिभुवन गुरुवर्यं भारती तीर्थमी। जगद्गुरु श्री श्री भारतीतीर्थ महास्वामिनः अस्मद्गुरवः अस्य दक्षिणाम्नाय शृंगेरी शारदापीठस्य षट्त्रिंशत्तमाः अधिपतयो भूत्वा सनातन वैदिकधर्मं श्रौतस्मार्त सदाचारं परिपालयन्तः सर्वानपि शिष्यजनान् अनगृह्णन्तः सकल शास्त्र नदीष्णाः जिज्ञासून् यथायोग्यं धर्मतत्त्वं ब्रह्मतत्त्वं च प्रबोधयन्तः भगवतीं शारदा परमेश्वरीं भगवन्तं श्रीमच्चन्द्रमौळीश्वरं च संपूजयन्तः तत्सन्निधौ निखिलास्तिकजनतायाः योगक्षेमौ प्रार्थयमानाः निखिल लोकवंद्याः विराजन्ते।